மலைய வீடியோ எடுக்கறப்ப उदुर्तमं वरुणपाशमस्मदमाधमं विमध्यमग्श्रथाया अथा वयमालित्यव्रते तवा नागसो अदितये स्याम अस्तभ्राद्या वृषभो अन्तरिक्षमविमेतवरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वे तानि वरुणस्य व्रतानि यत्किञ्चेदं वरुणदैव्ये जनेभिद्रोहं मनुष्याश्च नामसि अचिर्तीयत्तव धर्मा ययो विममानस्तस्मादेन सो देवलीरिषः कितवासो यद्रिपुन्न दीमियद्वाघा सत्यमुदयन्न विद्मा सर्वाता विश्वशिशिरेव देवाथादे श्यामवरुणप्रिया सह अवदेहेणो वरुण नमोभिरवयज्ञेभिरीमहे हविर्भिः क्षयन्नस्मभ्यमसुरप्रचेतो राजन्नेनागुंसि शिश्रथः कृतानि तत्त्वायामि ब्रह्मणा वल्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोद्युरुषगुं समान आयुः प्रमोषीः Yeah.
दधत्पथो वरुणः सूर्याय प्रार्णांसि समुद्रिया नदीनाम् सर्गो न सृष्टो अर्पतीरर्थायम् चकारमहीरवनीरहभ्यः आत्मा ते वातो रजानवीनोत्पशर्नभूर्निर्यवसे ससवान् अन्तर्मही बृहती रोदसीमे विश्वा ते धाम वरुण प्रियाणि परिस्पशो वरुणस्य स्मदिष्टा उभे पश्यन्ति रोदसी सुमेके प्रतावानः कवयो यज्जधीराः प्रचेतसो य इषयन्तमन्मा उवाच मे वरुणो मेधिरा यत्रिः सप्तनामाघ्न्या बिभर्ति विद्वान् पदस्य गुह्यानवोचद्युगाय विप्र उपराय शिक्षन् तिस्रोद्यावो निहिता अन्तरस्मिन् तिस्रो भूमिरुपरा षड्विधानाः वृत्सो राजा वरुणश्चक्र एतम् दिवि प्रेङ्खम् हिरण्ययम् शुभेकम् अवसिन्धुम् वरुणोद्यौरिवस्थाद्रप्सो न श्वेतो मृगस्तु विष्मान् गम्भीरशम् सोरजसो विमानः सुपारक्षत्रः सतो अस्य राजा यो मृळयाति जकृषे चिदागो वयम् स्याम वरुणे अनागाः अनो व्रतान्यदितेरर्धन्तो यूयम् पात स्वस्तिभिः सदा नः प्रशुन्ध्युवम् वरुणाय प्रेष्ठाम् मतिम् वसिष्ठमीळ्हुषे भरस्व ययीमर्वाच्चङ्करते यजत्रम् सहस्रामघम् वृषणम् बृहन्तम् अधान्वस्य सन्दृशम् जगन्वा नग्नेरनीकम् वरुणस्य मंसि स्वा अर्यदश्मन्नधिपा उवन्धोऽभिमा वपुर्दृशये निनीयात् आयद्रुहाववरुणश्च नावम् प्रयत्समुद्रमीरयावमध्यम् अधियदपाम् स्नुभिश्चरावप्रप्रेङ्खैङ्खया वहै शुभेकम् वसिष्ठम् अवरुणो नाव्याधादृशिम् चकारस्वपामहोभिः स्तोतारम् विप्रस्तुदिनत्वे अह्नान्योद्यावस्ततनन्यादुशासाः क्वा अत्यानिनौ सख्या बभूवुः स चावहेयत वृकम् पुराचित् बृहन्तम् मानम् वरुणस्वधावः सहस्रद्वारम् जगमागृहन्ते य आपिर्नित्यो वरुणप्रियः सन्त्वामागांसि कृणवत्सखा ते मातरेण स्वन्तो यक्षिन्भुजे मयन्धिष्मा विप्रस्तुवते वरूथम् ध्रुवासु त्वा सुक्षितिषु क्षियन्तो व्या अस्मत्त्वा शम्वरुणो मुमोचत् अवो वन्वाना अदितेरुपस्थाद्यूयम् पात स्वस्तिभिः सदा नः मोषु वरुणमृण्मयम् गृहम् राजन्नहङ्गमम् मृळा सुक्षत्रमृळय यदेमि प्रस्फुरन्निवधृतिर्नध्मातो अद्रिवः मृळा सुक्षत्रमृळय कृत्वः समः दीनदा अप्रतीपम् जगमाशुचे मृळा सुक्षत्रमृळय अपाम् मध्ये एतस्थिवाम् सन्तृष्णा विदच्चरितारम् मृळा सुक्षत्रमृळय यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्चरामसि अचित्ति यत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः ओ प्रीणातु हेमन्त शिशिरामृतोना
वर्ण सूक्तम् ओम श्री गुरुभ्यो नमः हरिः ओम ओम उदुत्तमं वर्णपाशमस्मतवाधमं विमध्यमग्रताय अता वयमादित्यव्रते तवा नो गशो अदितये स्याम अस्तप्न्याद्या मृषयो अंतरिक्ष ममिमीत वरिमाणं पृथिव्या आसीदधित्वा भुवनानि संभ्रात् विश्वेतानि वर्णस्य व्रतानि यक्किञ्चेतं वर्णदेव्ये जनेभिर्द्रोहं मनुष्या आश्चरामसि अचिन्ते यत्तव धर्मा ययो पिवमानस्तस्माद्देन सो देवरीरिषः कितवासो यत्रिरुपूर्णदेवी यत्वागा सत्यमुदयन्न विद्म सर्वाता विश्वस्थितिरेव देवातास्ते स्याम वर्णप्रयाशः अवते हेडो वर्ण नमो भिरव यज्ञे भिरीमहे हविर्भिः क्षयन्नस्मभ्या मसुर प्रचेतो राजन्नेनागुं सिसीरत कृतानिः तत्वायामि ब्रह्मणा वन्तमानस्तदा सा आस्ते यजमानो हविर्भिः अहेडमानो वर्णगुं भोद्युरुषगुं समान आयुप्रमोसि जुम्भगाय विद्महे पाशहस्ताय धीमहि तन्नो वर्ण प्रचोदयात् ॐ शान्ति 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 शान्तिः हरिः ॐ उदुत्तमं वरुणपाशमस्मदमाधमं विमध्यमग्श्रथाय अथा वयमादित्यव्रते तवा नागसो अदितये स्याम अस्तभ्नाद्या मृषभो अन्तरिक्षममिमेत वरिमाणं पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि यत्किञ्चेदं वरुणदैव्ये जनेभिद्रोहं मनुष्याश्चरामसि अचित्तीयत्तव धर्मा ययोऽपि ममानस्तस्मादेन सो देवरीरिषः कितवासो यद्रिपुर्नदेवि यद्वाघा सत्यमुदयन्न विद्म सर्वाता विश्वशिशिरेव देवाथादे श्याममरुणप्रिया सह अवतेहेडो वरुण नमोभिरवयज्ञेभिरीमहे हविद्भिः क्षयन्नस्मभ्यमसुर प्रचेतो राजन्नेनागुंसि शिश्रथ कृतानि तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणे गभोद्युरुषगुं समान आयुः प्रमोषीः प्रदत्पथो वरुणः सूर्याय प्रार्णांसि समुद्रिया नदीनां सर्गो न सृष्टो अर्पतीरर्तायञ्चकारमहीरवनीरहभ्यः आत्मा ते वातो रजानवीनोत्पशुर्नभूर्निर्यवसे सवान् अन्तर्मही बृहतीरोदसीमे विश्वा ते धाम वरुणप्रियाणि परिस्पशो वरुणस्य स्मदिष्टा उभे पश्यन्ति रोदसी सुमेके प्रदावानः कवयो यज्ञधीराः प्रचेतसो य इषयन्तमन्मा उवाच मे वरुणो मेधिरा यत्रिः सप्तनामाघ्न्या बिभर्ति
विद्वान् पदस्य गुह्यानवोचद्युगाय विप्र उपराय शिक्षन् तिस्रोद्यावो निहिता अन्तरस्मिन् तिस्रो भूमिरुपरा षड्विधानाः कृत्सो राजा वरुणश्चक्र एतन्दि विप्रेङ्खम् हिरण्ययम् शुभेकम् अवसिन्धुम् वरुणोद्यौरिवस्थाद्रप्सो न श्वेतो मृगस्तु विष्मान् गम्भीरशम् सोरजसो विमानः सुपारक्षत्रः सतो अस्य राजा यो मृळयाति जकृषे चिदाको वयम् स्यामवरुणे अनागाः अनो व्रतान्यदितेरर्धन्तो यूयम् पात स्वस्तिभिः सदा नः प्रशुन्ध्युवम् वरुणाय प्रेष्ठाम् मतिम् वसिष्ठमीळ्हुषे भरस्व ययीमर्वाच्चङ्करते यजत्रम् सहस्रामघम् वृषणम् बृहन्तम् अथान्वस्य सन्दृशम् जगन्वा नग्नेरनीकम् वरुणस्य मंसि स्वा अर्यदश्मन्नधिपा उवन्थोऽभिमा वपुर्दृशये निनीयात् आयद्रुहाववरुणश्च नावम् प्रयत्समुद्रमीरयावमध्यम् अधियदपाम् स्नुभिश्चरावप्रप्रेङ्खैङ्खया वहै शुभेकम् वसिष्ठम् अवरुणो नाव्याधादृशिम् चकारस्वपामहोभिः स्तोतारम् विप्रस्तुतिनत्वे अह्नान्योद्यावस्ततनन्यादुशासाः क्वा अत्यानिनौ सख्या बभूवुः स चावहेयत वृकम् पुराचित् बृहन्तम् मानम् वरुणस्वधावः सहस्रद्वारम् जगमागृहन्ते य आपिर्नित्यो वरुणप्रियः सन्त्वामागांसि कृणवत्सखाते मातरेण स्वन्तो यक्षिन्भुजे मयन्धिष्मा विप्रस्तुवते वरूथम् ध्रुवासु त्वा सुक्षितिषु क्षियन्तो व्या अस्मत्त्वा शम्वरुणो मुमोचत् अवोवन्वाना अदितेरुपस्थाद्यूयम् पात स्वस्तिभिः सदा नः मोषु वरुणमृण्मयम् गृहम् राजन्नहङ्गमम् मृळा सुक्षत्रमृळय यदेमि प्रस्फुरन्निवधृतिर्नध्मातो अद्रिवः मृळा सुक्षत्रमृळय कृत्वः समः दीनदा अप्रतीपम् जगमाशुचे मृळा सुक्षत्रमृळय अपाम् मध्ये एतस्थिवाम् सन्तृष्णा विदच्चरितारम् मृळा सुक्षत्रमृळय यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्चरामसि अचित्ति यत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः ओ Yeah.
प्रदत्पथो वरुणः सूर्याय प्रार्णांसि समुद्रिया नदीनाम् सर्गो न सृष्टो अर्पतीरर्तायञ्चकारमहीरवनीरहभ्यः आत्मा देवतो रजानवीनोत्पशुर्नभूर्निर्यवसे सवान् अन्तर्मही बृहती रोदसीमे विश्वा ते धाम वरुणप्रियाणि परिस्पशो वरुणस्य स्मदिष्टा उभे पश्यन्ति रोदसी सुमेके ऋतावानः कवयो यज्ञधीराः प्रचेतसो य इषयन्तमन्मा उवाच मे वरुणो मेधिरा यत्रिः सप्तनामाघ्न्या बिभर्ति विद्वान् पदस्य गुह्यानवो चद्युगाय विप्र उपराय शिक्षन् तिस्रोद्यावो निहिता अन्तरस्मिन् तिस्रो भूमिरुपरा षड्विधानाः कृत्सो राजा वरुणश्चक्र एतन्दिविप्रेङ्खम् हिरण्ययम् शुभेकम् अवसिन्धुम् वरुणोद्यौरिवस्थाद्रप्सो न श्वेतो मृगस्तु विस्मान् गम्भीरशम् सोरजसो विमानः सुपारक्षत्रः सतो अस्य राजा यो मृळयाति जकृषे चिदागो वयम् स्यामवरुणे अनागाः अनो व्रतान्यदि तेरर्धन्तो यूयम् पातः स्वस्तिभिः सदा नः प्रशुन्ध्युवम् वरुणाय प्रेष्ठाम् मतिम् वसिष्ठमीळ्हुषे भरस्व ययीमर्वाच्चङ्करते यजत्रम् सहस्रामघम् वृषणम् बृहन्तम् अधान्वस्य सन्दृशम् जगन्वा नग्नेरनीकम् वरुणस्य मंसि स्वा अर्यदस्मन्नधिपा उवन्धोऽभिमा वपुर्दृशये निनीयात् आयद्रुहाववरुणश्च नावम् प्रयत्समुद्रमीरयावमध्यम् अधियदपाम् स्नुभिश्चराप्रप्रेङ्खैङ्खया वहै शुभेकम् वसिष्ठम् अवरुणो नाव्याधादृशिञ्चकारस्वपामहोभिः स्तोतारम् विप्रस्तुति नत्वे अह्नायान्नोद्यावस्ततनन्यादुशासाः क्वा अत्यानि नौ सख्या बभूवुः स चावहेयत वृकम् पुराचित् बृहन्तम् मानम् वरुणस्वधावः सहस्रद्वारम् जगमागृहन्ते य आपिर्नित्यो वरुणप्रियः सन्त्वामागांसि कृणवत्सखा ते मातरेण स्वन्तो यक्षिन्भुजे मयन्धिष्मा विप्रस्तुवते वरूथम् ध्रुवासु त्वा सुक्षितिषु क्षियन्तो व्या अस्मत्पाशम् वरुणो मुमोचत् अवो वन्वाना अदितेरुपस्थाद्यूयम् पात स्वस्तिभिः सदा नः मोषु वरुणमृण्मयम् गृहम् राजन्नहङ्गमम् मृळा सुक्षत्रमृळय यदेमि प्रस्फुरन्निपदृतिर्नध्मातो अद्रिवः मृळा सुक्षत्रमृळय क्रत्वः समहदीनता अप्रतीपम् जगमाशुचे मृळा सुक्षत्रमृळय अपाम् मध्ये तस्थिवाम् सन्तृष्णा विदच्चरितारम् मृळा सुक्षत्रमृळय यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्चरामसि अचित्ति यत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः ओ उदुत्तमम् वरुणपाशमस्मदमाधमम् विमध्यमग्श्रथाय अथा वयमालित्यव्रते तवानागसो अदितये स्याम अस्तभ्नाद्या वृषभो अन्तरिक्षममिमेतवरिमानम् पृथिव्या आसीदद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि यत्किञ्चेदम् वरुणदैव्ये जनेभिद्रोहम् मनुष्याश्च नामसि अचित्तीयत्तव धर्मायुयोऽपि ममानस्तस्मादेन सो देवरीरिषः
कितवासो यत्रिपुर्न जीवियद्वाघ सत्यमुतयन्न विद्मा सर्वाता विश्वशिशिरेव देवाचादे श्यामवरुणप्रिया सह अवदेहेणो वरुणनमोभिरवयज्ञेभिरीमहे हविर्भिः क्षयन्नस्मभ्यमसुरप्रचेतो राजन्नेनागुंसिशिश्रथ कृतानि तत्त्वाय विब्रह्मणा वर्धमानस्तदाशास्ते यजमानो हविर्भिः अहेडमानो वरुणेह भोद्युरुषगुंसमान आयुः प्रमोषी